श्रीमन्नारायणीयं दशकं 29 अमृत आहारणम् असुरनिग्रहः च उत्गच्छतस्तव करादमृतं हरत्सु दैत्येषु तान् शरणाननुनीय देवान् सद्यस्तिरोदधितदेव भवत्प्रभावात् उद्यत्स्वयूथकलहादितिजा बभूवुः श्यामां रुचापि वयसापि तनुं तदानीं प्राप्तोऽसि तुङ्गकुचमण्डलभङ्गुरां त्वं पीयूषकुम्भकलहं परिमुच्य सर्वे तृष्णाकुला प्रतिययोस्त्वदुरोजकुम्भे का त्वं मृगाक्षि विभजस्व सुधामिमामिति आरूढरागविवशानभियाचतोमोन् विश्वस्यते मयि कथं कुलटास्मि दैत्याः इत्यालपन्नपि सुविश्वसितानतानीः मोदात्सुधा कलशमेषु ददत्सु सा त्वं दुश्चेष्टितं मम सहध्वमिति ब्रुवाणा पङ्क्तिप्रभेदविनिवेशितदेवदैत्या लीलाविलासगतिभिः समदासुदां ताम् अस्मास्वीयं प्रणयिनीत्यसुरेषु तेषु जोषं स्थितेष्वत समाप्य सुधां सुरेषु त्वं भक्तलोकवशगो निजरूपमेत्य स्वर्वानुमर्दपरिपीतसुधं व्यलावीः त्वक्तः सुधाहरणयोग्यफलं परेषु दत्त्वा गते त्वयि सुरै खलु ते व्यगृह्णन् घोरेतमूर्च्छति रणे बलिदैत्यमाया व्यामोहिते सुरगणे त्वमिहाविरासीः त्वं कालनेमि मतमालिमुखाञ्जगन्त शक्रो जगान बलिजम्भवलान् सपाकान् शुष्कार्द्रदुष्करवधे नमुचौ चलूने फेनेन नारदगिरान्यरुणोरणं त्वम् योषा वपुर्दनुजमोहनमाहितं ते श्रुत्वा विलोकनकुतूहलवान् महेशः भूतैः समं गिरिजया च गतपदं ते स्तुत्वा ब्रवीदभिमतं त्वमतोतिरोधाः आरामसी मणिचकन्दुकघातलीला लोलायमाननयनां कमनीं मनोज्ञां त्वामेष वीक्ष्य विगलद्वसनां मनोभू वेगादनङ्गरिपुरङ्गसमालिलिङ्ग भूयोऽपि विद्रुतवतीमुपदाव्य देवो वीर्यप्रमोक्षविकसत्परमार्थबोधः त्वन्मानितस्तव महत्त्वमुवाच देव्यै तत्तादृशस्त्वमववात निकेतनात् नारायण अखिलगुरो भगवान् नमस्ते।